संस्कृताय सुप्रभातम्। सम्प्रति वार्ताः श्रूयन्ताम्। द्यूतं प्राणान् हरति सिन्धनुरु निषिद्धमपि द्यूतं रहस्ये स्थले प्रवर्तते। IPL क्रिकेट स्पर्धासु किं वृन्दं विजयते इति पणं कुर्वाणाः द्यूतकाराः सन्ति। तत्र लक्षान्तर्व्यवहाराः नित्यं भवन्ति। मुदिबशव नामा तरुणः पणं रक्षितुं ऋणं कृतवान्, किन्तु तेन वृत्तानि वृन्दानि विजयं न लभन्त। उत्तमर्षेभ्यः किं वक्तव्यं, कथं नाम ऋणं निर्यातनीयं, केन मार्गेण कष्टं परिहरणीयमिति अजानन् मुदिबशवः स्वयं उद्बन्धनेन मरणम् आलिङ्गत्। नल महाराजस्य पाण्डवानां च कथां श्रुतवन्तोऽपि जनाः पुनः द्यूते प्रवर्तन्ते इति विषादस्य विषयः। अक्षैर्मादिव्यः इति श्रुतिः उपदिशति, तथापि धनाशया जना द्यूते प्रविशन्ति, मृत्युपाशे पतन्ति इति खिद्यामः। युवानः परिश्रमेण धनार्जनं कुर्वन्तु, द्यूतानि कुमार्गान् त्यजन्तु इति अस्माकं निवेदनम्। श्रोतारः अग्रे सरामः। विशेषान्वेषण दलस्य संरचना नवदेहली आम आदमी पक्षस्य राज्यसभा सदस्यायाः स्वाति मालीवाल वर्यायाः उपरि कृतस्य आक्रमणस्य सम्बन्धे अन्वेषणाय देहल्याः आरक्षकाणां विशेष अन्वेषण दलस्य संरचना अकारि इति अधिकारिणः अवोचन्। मुख्यमन्त्रिणम् अरविन्द केजरीवालं द्रष्टुं यदा सा तद्गृहम् अगमत्, तदा केजरीवालस्य आप्तसहायकः विभव कुमारः तस्याः उपरि आक्रमणम् अकरोत् इति अस्ति आरोपः। अतः इतः प्राक् आरक्षकाः विभव कुमारम् अबध्नन्। उत्तरदेहल्याः अतिरिक्तारक्षक वरिष्ठ अधिकारिणी अंजिता चिप्याला विशेषान्वेषण दलस्य नेतृत्वम् ऊढवती अस्ति। अन्वेषणाङ्गतया विचारणा सम्प्रति आरब्धा वर्तते। अग्रे सरामः। राष्ट्रीय भयोत्पादन निग्रह दिनं नवदेहले ह्यः मंगलवासरे आराष्ट्रं भयोत्पादन निग्रह दिनम् आचरितम्। भारतस्य पूर्वप्रधानी राजीव गान्धी अस्मिन्नेव दिने 1999तमे वर्षे तमिलनाडु प्रान्तस्य श्री पेरम्बुदूरु समीपे निर्वाचन भाषणे भयोत्पादना निग्रह दिनमिति केन्द्र मानवस्फोटकेन मृत्युम् अगात्। निर्वाचन भाषणे मानवस्फोटकेन मृत्युमगात् LTTE उग्रैः। तत्स्मरणे मे 22 दिनाङ्कः प्रतिवर्षं भयोत्पादना निग्रह दिनम् इति केन्द्र राज्य सर्वकारैः विविध संघ संस्थाभिः जनेभ्यः भयोत्पादनं विरुध्य जागरा प्रदानेन समाचर्यते। श्रोतारः अग्रे सरामः। नीति संहितायाः उल्लङ्घनं मुम्बै लोकसभा निर्वाचनस्य पञ्चमस्तरस्य निर्वाचने प्रचलति सति महाराष्ट्र राज्यस्य भूतपूर्वः मुख्यमन्त्री शिवसेना पक्षार्धस्य मुख्यस्थः उद्धव ठाकरे वर्यः पत्रिकागोष्ठीम् अकरोत्। तद्वारा नीतिसंहिता उल्लङ्घयत् इति भारतीय जनता पक्षः निर्वाचनायोगं प्रति आक्षेपपत्रम् अददात्। सोमवासरे सायं 5 समये पत्रिकागोष्ठ्यां ठाकरे वर्यः मुम्बई नगरे बहुत्र मतदान केन्द्रेषु मतदानं विलम्बेन भवत् अस्ति। प्रधानिनः नरेन्द्र मोदेः आदेशेन उद्देशपूर्वकतया निर्वाचनायोगः एवं कुर्वन् अस्ति। तत्रापि प्रतिपक्ष प्राबल्ययुत क्षेत्रेषु मन्दगत्या मतदान प्रक्रिया चलन्ती अस्ति इति आरोपितवान् आसीत्। अतः प्रतिकुर्वन् भारतीय जनता पक्षस्य घटकाध्यक्षः आशीष शेलार मतदान प्रक्रियायां चलन्त्यां सत्यामेव पत्रिकागोष्ठीकरणद्वारा उद्धव ठाकरे वर्यः नीतिसंहिताम् उल्लङ्घयत्, अतः तस्योपरि क्रमः स्वीक्रियेत इति आयोगं प्रति आक्षेपपत्रं प्रदत्तम् अस्ति इति अवदत्।
स्ववाचमनुवर्तयन् शेलारः ठाकरे वर्यः मोदेः विरोधे आधारहीनान् आरोपान् कुर्वन् वर्तते। किंच महाराष्ट्र सर्वकारः निर्वाचन आयोगस्य उपरि प्रभावं जनयन् वर्तते। मतदातॄन् अपमार्गे गमयितुं सः प्रायतत तस्य भणितायाः मिथ्यारूपाः एव अपमानिकाश्च इति वागाक्रमणम् अकरोत्। श्रोतारः अग्रे सरामः। विवादम् असृजत् भुवनेश्वरं पुरीनगरस्य अधिष्ठातृदेवः जगन्नाथस्वामी एव मोदेः भक्तः इति भणितिं प्रदाय पुरी लोकसभा क्षेत्रस्य भारतीय जनता पक्षस्य अभ्यर्थी संबित पात्रः विवादम् असृजत्। सोमवासरे मतदानस्य अनन्तरं सः पत्रकारैः सह वार्तालापम् अकरोत्। तदा सः महाप्रभु जगन्नाथः मोदेः भक्तः इति अवदत्। तस्य भणितये प्रतिकुर्वन्तौ कांग्रेस् पक्षः बिजू जनता दलपक्षस्य तीव्रतया वाक् आक्रमणम् अकुरुताम्। संबित पात्रः ओडिशा राज्यस्य अस्मितायाः भञ्जनम् अकरोत्। राष्ट्रीय माध्यमद्वारा सः क्षमां याचेत इति कांग्रेस् पक्षः आगृह्णात्। ओडिशा राज्यस्य जनानां भावनायै अनया भणित्या आघातः श्रमदनि इति मुख्यमंत्री नवीन पटनायकः आरोपयत्। विवादं निशम्य संबित पात्र वाक्स्खलनात् एवं मया अभाणि इति स्पष्टीकरोत्। श्रोतारः अग्रे सरामः। शिक्षकाय कारावासः मुजफ्फरपुर बिहार शाला शिक्षक कश्चन मोदय मतं न यच्छन्तु इति वर्गे असूचयत्। मुजफ्फरपुरस्य अम्रान मध्ये विद्यमान शालायाः शिक्षकस्य कथनं छात्राः स्वपोषकान् असूचयन्। एतद्विषये पोषकाः लिखितरूपेण आवेदनं क्षेत्र शिक्षणाधिकारिणे प्रादुः। अतः क्षेत्र शिक्षणाधिकारी शालां संदर्श्य छात्रान् व्यचारयत्। ततः शिक्षकं विरुद्ध्य आपादना पंजीकृता निर्वाचन नीति संहिताम् उल्लङ्घयत् इति आरक्षकाः शिक्षकं बद्ध्वा कारागृहं प्रैषयन्। श्रोतारः अग्रे सरामः। संस्थाभ्यः भायनं नवदेहली अंतर्राष्ट्रीय कृष्ण प्रज्ञा संघ इस्कॉन रामकृष्ण मिशन भारत सेवाश्रम संघस्य सेवा नैतिकतायै प्रख्याता वर्तन्ते। परं पश्चिम बंगालस्य मुख्यमन्त्रिणे मुक्त वेदिकायामेव तान् भाययन्ति वर्तते। मतकोशं रक्षितुं सा एवं कुर्वन्ति वर्तते इति भारतस्य प्रधानी मोदिः आक्षिपत्। वयं राजकीयात् दूरे एव वर्तामहे यस्य पक्षस्यापि अभ्यर्थिनः परतया वयं मतयाचनां न कुर्मः। वयं समाजसेवादिशि प्रवृत्ता इति रामकृष्ण मिशन असूचयत्। सप्तोत्तर शतस्य वर्षेभ्यः पुरातनी संस्था अस्माकं भारत सेवाश्रम समाजसेवायां वयं निरताः। वयं यदापि राजकीय कार्येन प्रवृत्ताः इति भारत सेवाश्रमः अकथयत्। केचन संघाः टीएनसी विरुद्ध्य कार्यरताः इति पश्चिम बंगालस्य मुख्यमन्त्रिणे ममता ब्यानर्जी सार्वजनिक सभायाम् अवदत्। तत्विरुद्ध्य एवं रामकृष्ण मिशन भारत सेवाश्रमाभ्याम् उत्तरं प्रदायि। अग्रे सरामः। दशकत्रयानन्तरं मतदानं मुम्बई गतवर्षे भारतीय पौरत्वं प्राप्तवान् ख्यातः नटः अक्षय कुमारः सोमवासरे मुम्बई मध्ये मतदानम् अकरोत्। भारतीय पौरत्व प्राप्तेः अनन्तरम् एतस्य प्रथमं मतदानम् इदम्। नवत्योत्तर नवदशवर्ष दशके तेन अभिनीतानि 15 चलच्चित्राणि पराजयम् अनुभवन्। तदा केनडा नागरिकत्वं प्राप्नोत् अक्षय। तदनन्तरम् एतस्य चलच्चित्राणि यशः प्राप्तानि। ते नवदशोत्तर 2000 वर्षे भारतीयं पौरत्वम् अपेक्ष्य आवेदनम् अर्पयत्। त्रयोविंशत्योत्तर 2000 वर्षे एतेन भारतीय पौरत्वं प्राप्तम् आसीत्। पंचमस्तरस्य निर्वाचने 57% पर्यन्तं मतदानं 49 लोकसभा क्षेत्रेषु सञ्जातमिति निर्वाचन आयोगः असूचयत्। श्रोतारः अग्रे सरामः। क्रीडा कौशलं विद्वान् श्रीनिवास मैसूरु अस्मत्वस्य भ्रातृत्वस्य च सम्बन्धं कल्पयति। क्रीडा बाल्यस्य स्मरणे क्रियमाणे क्रीडितक्रीडाः मिलित्वा क्रीडितारः तेषां चेष्टादिकं दृश्यन्ते मनोदर्पणे।
मनांसि संयोज्य भद्र ग्रंथिं कृत्वा संयुज्यमाना ब्रह्मशक्तिः क्रीडासु वर्तते। न केवलं मनुजेषु प्राणी पक्षिणोऽपि आहार रक्षणाभ्यां सह परस्परं चेष्टाः कुर्वन्तः मिलन्ति इति द्रष्टुं शक्यते। क्रीडानाम् एतन्माया वैभवं को वा स्मृत्वा न नन्दति। प्रसृताच्छादन क्रीडानाम् आप्यायनं विशेषता च वक्तुं न शक्यते। करकुशल कलानां देहे प्रसृताच्छादन क्रीडा सौन्दर्यं सम्पुष्य क्रीडा कौशलं वर्धितम्। मैसूरु प्रदेशस्य पुराणम् एकम् आदिशक्तिं क्रीडा प्रपञ्चेन सह समयोजयत्। नंजनगुडु उपमण्डलस्य कल्ले ग्रामस्य क्षेत्रपालिका कैवल्या देवी सूर्ये स्वगृहे रात्रे गाढान्धकारे कैवल्या देवी स्वालयात् बहिः आगत्य स्वग्रामस्य सीम्नः प्रदक्षिणं कृत्वा समीपे एव वने आहारं निर्मीय भुक्त्वा उषः कालात् पूर्वं स्वालयस्य शिलाफलके उट्टङ्कितरन्ध्रेषु सीताक्रीडां क्रीडित्वा स्वमनसो रञ्जनं कृत्वा स्वबिम्बे ऐक्याभवत् इति ऐतिह्यम्। त्रयोदशे शतके इंद्रायणी नद्याः तीरे संत ज्ञानेश्वरः अद्यतन्याः सर्पनिस्त्रेणी क्रीडायाः मूलं मोक्षपटम् अरचयत्। बालेषु धर्मप्रज्ञायाः विकसनार्थं सर्पनिस्त्रेणिकादि रूपकाणि उपयुज्य रचिता ज्ञानचौपट क्रीडा इयम्। भारतात् निर्यातकृत क्रीडासु समग्र विश्वस्य बालकेभ्यः शुभाशुभयोः सूचनकर्त्री एका एव क्रीडा इयम्। एकस्मिन् काले सृष्टाः भूत्वा सामाजिकोपायनानि भूत्वा नर जनरञ्जकाः भूताः क्रीडाः पुराणेतिहास प्रसंगानां द्वारा स्मारयितुमेव एतत् क्रीडा कौशलं भूतारः अग्रे। श्री जाइए ग्लोब लिंक प्रशस्ते मैसूरु प्रतिवर्षं मिटाक्स प्रोग्राम आविश्वं पदवीधर छात्रेभ्यः मासत्रयावधिक फेलोशिप द्वारा केनडा देशस्य डायनमिक नवीन संशोधनानुभवं प्रवेष्टुं साहाय्यं करोति। तदर्थं मैसूरु विश्वविद्यालयस्य परीक्षां कुलसचिवः डॉक्टर बस्प इत्यस्य पुत्री श्रीजा मिटाक्स ग्लोब लिंक रिसर्च प्रशस्तिम् अलभत। तदनुसारं श्रीजा केनडा देशस्य मेक मास्टर विश्वविद्यालये वर्षस्य अस्य मे 23 दिनाङ्कतः अगस्त 20 दिनाङ्कपर्यन्तम् औषधाभ्यर्थिनां परिणामकारत्वस्य उभनार्थं नूतन यंत्र शिक्षण विधानानीति विषयेन सह संशोधनाध्ययनं करिष्यति। सद्यः श्रीजा बिर्ला इंस्टीट्यूट ऑफ टेक्नोलॉजी इत्यत्र संगणक विज्ञाने बीटेक रसायनशास्त्रे स्नातकोत्तर पदवी शिक्षणं प्राप्नुवन्ती वर्तते। अग्रे सरामः। सुभाषितानाम् अर्थलोको रमणीय डॉक्टर वीडी हेगड़े मैसूर। भुवि वीतचिन्तः पुमान् कोष्टि निर्धनः तु बहुविधया चिन्तया बाध्यते प्रत्यहं विपुलम् अत विपुलम् इतरेपि निर्धनस्य बुद्धिः नश्यति। सुभाषित रत्नात् उद्धृता सूक्तिः तमेव भावं सम्यक् अभिधत्ते। नश्यति विपुलमतेरपि बुद्धिः पुरुषस्य मन्दविभवस्य घृतलवण तैलतण्डुलवस्त्रेन्धन चिन्तया सन्ततम्। नश्यति विपुलमतेरपि बुद्धिः पुरुषस्य मन्दविभवस्य घृतलवण तैलतण्डुलवस्त्रेन्धन चिन्तया सततम्। दुर्बलोऽपि बहुसहायः कार्यं साधयति। यथा नगापगा महानद्या सम्भूय समुद्रम् अभ्येति तथैव इति शिशुपालवधे सम्यक् उक्तम्। बृहत्सहायः कार्यान्तं छोधियानपि गच्छति शम्भूयाम्भोधिमभ्येति महानद्या
नगापगा बृहत्सहाय कार्यन्तं बृहत्सहायः कार्यान्तं क्षोधियानपि गच्छति शम्भूयाम्भोरिमप्येति महानद्या नगापगा मित्रः सूर्यः सूर्यस्य मित्र इति नाम कुतः कृतम् ऋग्भाष्यात् उद्धृतः श्लोकोऽयं मित्रपदस्य अर्थः मित्रपदस्यार्थलावण्यं व्युत्पत्त्या प्रदर्श्यते मित्त्वात्रातीति मित्रोऽयं मितमः कर्णः करोति वा मितं रातीति वा नित्यं मित्तं रमयतीति वा यथा मैनाकः समुद्रे चिरं मग्नोऽपि मार्दवं न भजते तथैव वेदांत निष्णातोऽपि दुर्जनः साधुर्न भवति भामिनी विलासात् उद्धृता सूक्तिः यं सुखबोधं जनयति निष्णातोऽपि वेदान्ते साधुत्वं नैति नुदुर्जनः अचिरं जलनिधौ मग्नः मैनाक इव मार्दवम् दुर्जन मैनाको कर्हि चिन्न परिवर्तते इति आशय। प्रिय श्रोताराध्यतनीयाः वार्ताः अत्रैव समाप्यन्ते मिलामः पुनः अभिनववार्ताभिः सह श्वः तावत् मङ्गलं भवतु नमः संस्कृताय।